इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् भारतीययुवकानां क्षमतायाः विषये सम्पूर्णः विश्वः आकर्षितः अस्ति। गुजरातस्य वडतालनगरे श्री स्वामिनारायणमन्दिरस्य 200तमवर्षपूर्त्यर्थम् आयोजिते कार्यक्रमे सः सम्बोधयन् आसीत्। न्यायमूर्ति संजीव खन्ना अद्य भारतस्य 51तमस्य मुख्य न्यायाधीशस्य शपथवचनं स्वीकृतवान्। झारखण्ड राज्ये विधानसभा निर्वाचनस्य प्रथमस्य चरणस्य प्रचारः अद्य समाप्तः अभवत्। केन्द्रेण छत्तीसगढ़, ओडिशा, पश्चिम बंगाल राज्याणां कृते 26,700 कोटिरूप्यकाणां तिस्रः परियोजनाः स्वीकृताः सन्ति। रूसेन अमेरिकायां राष्ट्रपति निर्वाचनस्य अनन्तरं डोनाल्ड ट्रम्पस्य, व्लादिमीर पुतिनस्य च मध्ये दूरभाषमाध्यमेन वार्तायाः खण्डनं कृतम्। संयुक्तराष्ट्रवार्षिक जलवायु परिवर्तन सम्मेलनं COP29 अद्य अजरबैजानदेशस्य बाकुनगरे समारभत। अपि च अन्ताराष्ट्रिय चलच्चित्र महोत्सवे सत्यजीत रे लाइफ टाइम अचीवमेंट इति पुरस्कारः ऑस्ट्रेलियायाः प्रसिद्ध चलच्चित्र निर्मात्रे फिलिप नायस इत्यस्मै प्रदास्यते। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् भारतीय युवकानां क्षमतायाः विषये सम्पूर्णः विश्वः आकर्षितः अस्ति इति। सः अवदत् यत् अद्यत्वे विश्वस्य अधिकांशाः नेतारः स्वदेशे कार्यार्थं कुशल जनशक्तियुतान् भारतीय युवान् अपेक्षन्ते। श्री मोदी अद्य प्रातः गुजरातस्य वडतालनगरे श्री स्वामिनारायणमन्दिरस्य 200तमवर्षपूर्त्यर्थम् आयोजिते कार्यक्रमे सम्बोधयन् आसीत्। सः अवदत् यत् भारतस्य यूनां कृते वैश्विकाग्रहः इतोपि वर्धमानः भविष्यति। भगवान श्री स्वामीनारायण ने हमें बताया है कि बड़े लक्ष्य कठोर तप से हासिल होते हैं। उन्होंने हमें बताया राष्ट्र को निर्णायक दिशा दिखाने की क्षमता युवा मन में होती है। उन्होंने हमें सिखाया कि युवा राष्ट्र का निर्माण कर सकते हैं और करेंगे। इसके लिए हमें सशक्त, समर्थ और शिक्षित युवाओं का निर्माण करना होगा। विकसित भारत के लिए हमारे युवा सशक्त होने चाहिए। स्किल्ड युवा हमारी सबसे बड़ी ताकत बनेंगे। सः अवदत् यत् भगवता स्वामिनारायणेन 200 वर्षेभ्यः पूर्वं स्थापितस्य वडगल धाम इत्यस्य आध्यात्मिकचेतनां जनाः जीवितवन्तः। श्री मोदी अवदत् यत् अयम् अवसरः भारतीय संस्कृतेः सार्वकालिक प्रवाहस्य प्रमाणम् अस्ति। प्रधानमन्त्रिणा देशवासिनो विकसित भारतस्य संकल्पं स्वीकृत्य आगामि 25 वर्षेषु तत्साधयितुं सक्रियरूपेण योगदानं दातुम् आग्रहः कृतः। सः नूतनावधेः कुशलकर्मचारिणां विकासाय सर्वकारस्य महत्वपूर्णान् प्रयत्नान् उल्लिखितवान्। प्रधानमन्त्री शिक्षायाः, कौशलविकासस्य, व्यसनमुक्तेः च क्षेत्रेषु स्वामिनारायणपन्थस्य उल्लेखनीयस्य योगदानस्य प्रशंसाम् अकरोत्। तथा च आध्यात्मिकताया आधुनिकतायाः सम्मिश्रणेन नवसमाजस्य निर्माणम् अकरोत्। स्वस्य सर्वकारस्य विकासभिः और विरासतभिः इत्यस्य मूलदर्शनं पुनरावर्तयन् सः अवदत् यत् कः अपि देशः स्वपरम्परायाः संरक्षणं विना प्रगतिं कर्तुं न शक्नोति। श्री मोदी भारतस्य जनानाम् आध्यात्मिक नेतॄणां च आह्वानम् अकरोत् यत् ते देशस्य समृद्धायाः परम्परायाः विषये गर्वं कुर्वन्तु तथा च तत् आगामि समाजं प्रति प्राप्नुयात् इति सुनिश्चितं कुर्युः। मन्दिरस्य 200 वर्षाणि पूरयितुम् उत्सवेषु भागं ग्रहीतुं देश-विदेशात् सहस्रशः तीर्थयात्रिकाः गुजरातस्य खेड़ा मण्डलस्य वडताल नगरं प्राप्तवन्तः। अस्मिन् मासे 7 दिनाङ्के पोथीयात्रया, कलशयात्रया च सह समारभ्य एषः उत्सवः नवम्बर मासस्य 15 दिनाङ्कपर्यन्तं प्रचलति। न्यायमूर्तिः संजीव खन्ना अद्य भारतस्य 51तमस्य मुख्य न्यायाधीशस्य शपथवचनं स्वीकृतवान्। राष्ट्रपतिः द्रौपदी मुर्मुवर्या राष्ट्रपतिभवने एकस्मिन् समारोहे न्यायमूर्ति खन्ना इत्यस्मै पदस्य शपथवचनं प्रायच्छत्। संजीव खन्ना न्यायाधीशत्वेन DY चन्द्रचूडः इत्यस्य उत्तराधिकारी जातः, यः कार्यालयात् निवृत्तः अभवत्।
उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमन्त्री नरेन्द्र मोदी, अनेके केन्द्रीय मन्त्रिणश्च, सर्वोच्च न्यायालयस्य न्यायाधीशा च अन्यैः सह मिलित्वा अस्मिन् समारोहे भागम् अगृह्णन्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। झारखण्ड राज्ये विधानसभा निर्वाचनस्य प्रथमस्य चरणस्य प्रचारः अद्य समाप्तः। अस्मिन् चरणस्य मतदानम् अस्मिन् मासे 13 दिनाङ्के 43 निर्वाचनक्षेत्रेषु भविष्यति। दलप्रचारकाः स्वपक्षस्य अभ्यर्थिनां कृते मतदातॄन् आकर्षयितुम् अन्तिमप्रयासान् कृतवन्तः। भाजपादलस्य वरिष्ठः नेता प्रधानमन्त्री च नरेन्द्र मोदी अद्य झारखण्ड राज्ये भाजपा कार्यकर्तृभिः सह मेरा बूथ सबसे मजबूत इति अभियानस्य अन्तर्गतं वार्तालापम् अकरोत्। झारखण्डस्य राज्यस्य द्रुतविकासाय द्वियन्त्रसर्वकारस्य आवश्यकता अस्ति इति मोदी अवदत्। दलस्य संघटनात्मकक्षमतायाः उल्लेखं कुर्वन् प्रधानमन्त्री अवदत् यत् भाजपादलं स्वयमेव संघटनाधारेण विनिर्मितम् अस्ति, अतः तस्य निर्वाचनपद्धतिः संघटनस्य कार्यकर्तॄणां च आधारेण भवति। अपरत्र जेएमएम दलस्य वरिष्ठनेता मुख्यमन्त्री च हेमन्त सोरेनः इत्यनेन आरोपः प्रख्यापितः यत् एनडीए दलस्य कार्यकाले झारखण्डस्य हितानाम् अपि उपेक्षा सञ्जाता। पलामूनगरस्य हुसैनाबाद नगरे निर्वाचनसभां सम्बोधयन् सोरेनः इति कथयन् आरोपं प्रख्यापितवान् यत् एनडीए सर्वकारः राज्ये बहूनि महत्वाकांक्षी परियोजनाः स्थगयति। केन्द्रीय गृहमन्त्रिणः अमितशाहस्य अध्यक्षतायाम् एकया उच्चस्तरीय समित्या छत्तीसगढ़, ओडिशा, पश्चिमबंगाल राज्याणां कृते न्यूनातिन्यूनं 26,700 कोटिरूप्यकाणां 3 परियोजनाः स्वीकृताः सन्ति। एतेषां परियोजनानाम् अनुमोदनं राज्येषु अग्निशमनसेवायां विस्ताराय, आधुनिकीकरणाय च कृतमस्ति। गृहमन्त्रालयेन एकस्मिन् वक्तव्ये प्रोक्तं यत् समित्या छत्तीसगढ़ाय न्यूनातिन्यूनं 48,100 कोटिरूप्यकाणि, ओडिशायै 1,200 कोटिरूप्यकाणि, पश्चिमबंगालाय च न्यूनातिन्यूनं 70,300 कोटिरूप्यकाणि स्वीकृतानि सन्ति। रूसेन अद्य तासां सूचनानां खण्डनं कृतं यासु प्रोक्तमासीत् यत् अमेरिकायां विगतसप्ताहस्य राष्ट्रपतिनिर्वाचने रिपब्लिकन प्रत्याशिनः विजयानन्तरं निर्वाचितस्य राष्ट्रपतिनः डोनाल्ड ट्रम्पस्य रूसस्य राष्ट्रपतिनः व्लादिमीर पुतिनस्य च मध्ये दूरभाषमाध्यमेन संवादः सञ्जातः। मॉस्को नगरे एकं दैनिकवार्ताहरं कथयन् क्रेमलिनस्य प्रवक्ता दिमित्री पेस्कोवः संवादस्य खण्डनं कुर्वन् प्रोक्तवान् यत् एतादृशः कः अपि संवादः द्वयोर्मध्ये नाभवत्। संयुक्त राष्ट्र वार्षिक जलवायु परिवर्तन सम्मेलनं COP29 अद्य अजरबैजान देशस्य बाकू नगरे आरभत। सप्ताहद्वयस्य अस्य कार्यक्रमस्य माध्यमेन जलवायु परिवर्तनेन प्रभावितानां संवेदनशील देशानां च कृते जलवायु वित्तस्य नूतन लक्ष्याणि साधयितुं ध्यानं केन्द्रितं करिष्यते। वैश्विक जलवायु वित्त संरचनायाः निर्माणे भारतं महत्वपूर्णां भूमिकां निरवहत्। बाकू नगरे भारतं जलवायु वित्तस्य नूतनं लक्ष्यम् अन्विष्यति यत् नवाधिक-2000 वर्षे स्थापितस्य $100 बिलियन मूल्यस्य पुरातन वार्षिक लक्ष्यात् बहुवधिकं भविष्यति। भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवः IFFI इत्यस्य 55तमं संस्करणं नवम्बर मासस्य 20 दिनाङ्कात् गोवायां समारप्स्यते। अद्य नवदिल्ल्यां आयोजिते एकस्मिन् वार्ताहर सम्मेलने सूचना प्रसारण राज्यमन्त्री डॉक्टर एल मुरुगनः प्रोक्तवान् यत् IFFI इत्यस्मै चलच्चित्र निर्मातृभिः दर्शकैः च अत्यधिकं समर्थनं प्राप्यते। डॉक्टर मुरुगनः प्रोक्तवान् यत् एषः महोत्सवः बृहत्तमेषु चलच्चित्र महोत्सवेषु एकः अस्ति। सः प्रोक्तवान् यत् भारतीय चलच्चित्रेण देशस्य अर्थव्यवस्थायां महत्वपूर्णा भूमिका अपि प्रदायते। श्री जाजू अकथयत् यत् अस्मिन् वर्षे ऑस्ट्रेलिया महोत्सवस्य केन्द्रम् अपि अस्ति। महोत्सवस्य आरम्भः ऑस्ट्रेलियायां भविष्यति इति वार्ताः।